जन्तुवो जलदश्यामाः सारङ्गज्याघातकर्कशाः त्रैलोक्यनगरारम्भ चत्वारो हरिबाहवः। काव्यकारणं विचार्यते। मम्मटेन काव्यस्य प्रयोजनं कविं सहृदयं च आश्रित्य प्रतिपादितम्। एतदनन्तरं काव्यस्य कारणम् अपि कविं सहृदयं च समाश्रित्य प्रतिपादितं वर्तते इति काव्यप्रकाशस्य विवरणटीकायां स्पष्टं वर्तते। अस्तु अवतरणवाक्यं वर्तते। एवं अस्य प्रयोजनम् उक्त्वा कारणम् आह। एवं अनेन प्रकारेण कविसहृदयाभिप्रायेण अस्य काव्यस्य प्रयोजनं फलम् उक्त्वा अस्य काव्यस्य कारणम् आह कथयति निरूपयति कः तग्रन्थकृत् ग्रन्थकारः मम्मटः। अत्र काव्यकारणनिरूपणकारिका वर्तते शक्तिर्निपुणतालोक शास्त्रकाव्याद्यवेक्षणात् काव्यज्ञशिक्षयाभ्यास इति हेतुः तदुद्भवे। तस्य काव्यस्य उद्भवः तदुद्भवः। तत्र काव्यस्य उद्भवे इति हेतुः वर्तते। इति पदेन पूर्वोक्ताः त्रयः पदार्थाः परामृष्टाः सन्ति। तत्र के सन्ति तर्हि उच्यते शक्तिः। शक्तिः शक्नोति अनया काव्यं कर्तुम् अथवा काव्यं भावयितुं कश्चन इति शक्तिः। तत्र शक्तिः हेतुः भवति, काव्यस्य कारणं भवति। तत्र शक्तिः का वर्तते तर्हि मम्मटेन उच्यते शक्तिः कवित्वबीजरूपः संस्कारविशेषः। अन्तःकरणे नाना संस्काराः भवन्ति। तत्र कश्चन एकः संस्कारः वर्तते यः काव्यं जनयति। स संस्कारविशेषः अत्र शक्तिपदेन उक्तः। संस्कारः यः वर्तते तत्र विशेषो नाम काव्यजनकत्वम् अस्ति। काव्यजनकत्वेन अत्र संस्कारे विशेषः अस्ति। एवं संस्कारविशेषरूपः यः वर्तते या वर्तते शक्तिः, सा शक्तिः कवित्वस्य बीजं वर्तते। अतएव संस्कारविशेषस्य विशेषणं दत्तं कवित्वबीजरूपः। कवित्वस्य बीजम् एव स्वरूपं वर्तते यस्य सः। तर्हि किं नाम कवित्वम्? अत्र
कविपदेन काव्यकर्ता एवं च सहृदयोऽपि ग्रहीतुं शक्यते। यस्मिन् सहृदये एष संस्कार विशेषः तिष्ठति स एव काव्यं भावयितुं समर्थः भवति। एवं च एष संस्कार विशेषः यस्मिन् भवति स एव काव्यं निर्मातुं प्रभवति। अतः कवित्वरूपेण कवित्वशब्देन अत्र सहृदयत्वम् अपि ग्राह्यम् एवं काव्यकर्तृत्वम् अपि उभयम् अपि ग्राह्यम्। यदि बीजं न भवति तर्हि वृक्षः अपि न भवति। अतः अत्र बीजस्थानीयः वर्तते एष संस्कार विशेषः। वृक्षं प्रति बीजं प्रधानं कारणं भवति, उपादान कारणं भवति। अन्यानि मृत्तिकादीनि जलादीनि च कारणानि तत्र सहकारीणि भवन्ति। बीजाभावे एतानि मृत्तिकादीनि वृक्षं जनयितुं यथा अलं न भवन्ति तथैव एतं संस्कार विशेषं विना, एतां शक्तिं विना काव्यं भावयितुम् अथवा निर्मातुं न शक्यते। अतः शक्ति कवित्व बीज रूपः संस्कार विशेषः। अत्र शक्ति पदस्य व्याख्यानं टीकासु प्रतिभापदेनापि दृश्यते। तर्हि अत्र विचारणीयं किं शक्ति प्रतिभयोः अभेदः वर्तते अथवा भेदः। केचन टीकाकाराः वदन्ति यत् शक्तिस्तु मम्मटेन संस्कार विशेषः उक्तः, किन्तु प्रतिभा या वर्तते सा तु नवनवोन्मेषशालिनी प्रज्ञा उक्ता। यस्यां प्रज्ञायां नवनवोन्मेषाः भवन्ति। या प्रज्ञा नवनवविषयाकारं बिभर्ति सा एव प्रतिभा शब्देन उक्ता। अत्र विचारः विशेषरूपेण प्रवर्तते यत् एषा प्रज्ञा का अस्ति। क्वचित् प्रज्ञापदस्थाने बुद्धिपदमपि श्रूयते। तत्प्रज्ञा बुद्धिवाजा यथा वर्तते सा न्यायदर्शनसम्मता भवितुं नार्हति। यतो हि न्यायसम्मता बुद्धिः क्षणिकत्वं बिभ्रति। अतः क्षणिकबुद्धिः नवनवाकारान् परिणामान् या नवनवाकार विषयान् ग्रहीतुं समर्था न भवितुम् अर्हति। अतः सांख्यसम्मतं यत् वर्तते अंतःकरणतत्त्वम्, अंतःकरणम् एव अत्र प्रज्ञाशब्देन बुद्धिशब्देन च ग्राह्यम्। अतः अंतःकरणस्य नवनवविषयाकारेण यः परिणामः भवति तं परिणामं प्रति एष संस्कार विशेषः कारणं वर्तते। प्रधानं कारणं बीजस्थानीयं कारणं वर्तते।
एतत् संस्कार विशेष विशिष्टम एव अंतःकरणम प्रतिभा वक्तुं शक्यते, प्रज्ञा वक्तुं शक्यते। एवं अत्र पुनः प्रश्नः भवति, एतादृश व्याख्याने तु शक्तिः प्रतिभां प्रति कारणं भवति, किन्तु मम्मटेन पूर्वमुक्तम् अस्य प्रयोजनम् उक्त्वा कारणं वाह। तत्काव्यस्य कारणम् अत्र प्रतिपाद्यते, न तु प्रतिभायाः कारणम्। अत्र तु संस्कार विशेषस्य प्रतिभां प्रति कारणता प्रतिपादिता। तर्हि अस्य उत्तरम् एवं दातुं शक्यते, शक्त्यादयः प्रतिभोत्पत्ति द्वारा काव्यं प्रति कारणानि भवन्ति अथवा काव्यं प्रति कारणं भवन्ति मम्मट मते। प्रतिभा व्यापारः वर्तते, शक्त्यादिभिः तादृशी प्रतिभा नवनवोन्मेषशालिनी प्रज्ञा समुत्पद्यते, सा एव प्रतिभा भवति। अतः प्रतिभारूप व्यापार द्वारा शक्त्यादीनां काव्यं प्रति कारणत्वस्य प्रतिपादने कश्चन विवादः, काचन विप्रतिपत्तिः न भवति। तज्जन्यजनकश्च व्यापारः उच्यते इति प्रसिद्धमेव। शक्त्यादिजन्या वर्तते प्रतिभा, एवं शक्त्यादिजन्यस्य काव्यस्य जनिका अपि प्रतिभा भवति। अतः प्रतिभा व्यापारभूता वर्तते। अतः व्यापार द्वारा, प्रतिभा रूप व्यापार द्वारा काव्य कारणं मम्मटेन प्रतिपाद्यते इति कथनेपि नास्ति काचन विप्रतिपत्तिः। अस्तु, कवित्व बीज रूपः एषः यः संस्कार विशेषः वर्तते, स सहृदये काव्य भावना योग्यतां जनयति। अर्थात भावयित्री प्रतिभा या सहृदये भवति, तां भावयित्रीं प्रतिभां प्रति अस्य संस्कार विशेषस्य कारणत्वं भवति। एवं कवौ या कारयित्री प्रतिभा वर्तते, तां कारयित्रीं प्रतिभां प्रति एष कश्चन संस्कार विशेषः, अदृष्ट विशेषः वर्तते, यः कविनिष्ठां प्रतिभां जनयति। संस्कार शब्दस्य प्रयोगः अदृष्टेपि समुपलभ्यते। अतः पंडितराजेन यदुक्तं यत् प्रतिभां प्रति क्वचित् अदृष्टं कारणं भवति, एवं क्वचिच्च व्युत्पत्त्यभ्यासौ इति। किन्तु मम्मटेन यत्र प्रतिपाद्यते यत् प्रतिभां प्रति, प्रतिभा एव काव्यं प्रति कारणं तु अस्ति, किन्तु प्रतिभां प्रति एतेषां सम्मिलितानां कारणता वर्तते इति मम्मटः वदति। पंडितराज मते तु विलक्षणा दृष्टम एव प्रतिभां प्रति कारणम्, एवं च व्युत्पत्त्यभ्यासोऽपि कारणम्। अयमेव उभयोः भेदः वर्तते। अस्तु, तो शक्ति कवित्व बीज रूपः संस्कार विशेषः वर्तते। यां विना काव्यं न प्रसरेत्,
यां शक्तिं विना काव्यस्य प्रसारः न भवति, काव्यं बहुली न भवति। एतस्य संस्कार विशेषस्य अभावे कविः यत् किंचित् लिखति तत् काव्यमेव न भवति। कथंचित् काव्यं यदि भवति तर्हि अधिकं काव्यं कर्तुं स न प्रभवति। अतएव बहवः समवलोक्यन्ते यत् केचन श्लोकाः रमणीयाः तैः निर्मिताः, किन्तु बहूनि काव्यानि तैः न कृतानि। तो यां विना काव्यं न प्रसरेत्, शक्तिं विना। एषा शक्तिः, एष संस्कार विशेषः प्रतिभां जनयति। तस्मादेव कारणात् बहुषु टीकासु शक्तिः प्रतिभापदेन अपि व्याख्याता वर्तते। यां विना काव्यं न प्रसरेत्, कवौ काव्यस्य प्रसारः न भवति, काव्यस्य उत्पत्तिः एव न भवति, काव्यस्य बाहुल्येन तत्र उद्भवः न भवति। एवं प्रसृतं वा उपहसनीयं स्यात्। अत्र वाक्ये काव्यम् इति पदम् अनुवर्तते, अतः प्रसृतं वा काव्यम् उपहसनीयं भवति। यदि कविगतया कारयित्र्या प्रतिभया काव्यं प्रसृतं, काव्यं बहुलीभूतं, किन्तु कवौ यदि भावयित्री प्रतिभा न भवति तदा तत् काव्यम् उपहसनीयं भवति। एवम् अर्थः भवति भावयित्र्या कारयित्र्या प्रतिभया प्रसृतं बहुलीभूतं समुत्पन्नं काव्यं भावयित्र्याः प्रतिभायाः अभावे उपहसनीयं भवति, उपहासपात्रं भवति। समवलोक्यते यत् बहूनि काव्यानि यानि सन्ति, कविप्रतिभा समुद्भूतानि यानि सन्ति, तानि तैः असहृदयैः उपहस्यन्ते। अरे किमेतत् लिखितं, बाणभट्टादीनां यानि काव्यानि सन्ति, यानि कारयित्र्या प्रतिभया समुत्पन्नानि, तानि तैः जनैः उपहस्यन्ते, येषु येषु जनेषु एष संस्कार विशेषः कवित्वस्य सहृदयत्वस्य बीजभूतः यः वर्तते संस्कार विशेषः, स यदि तत्र न तिष्ठति, एतत् संस्काराभावे तत्र काव्यस्य प्रसारः न भवति, काव्यस्य समुल्लासः तत्र न भवति। अतः एकं व्याख्यानम् एवं कविपरत्वेन सहृदयपरत्वेन च कृतं वर्तते। अपरं व्याख्यानं तु प्रसिद्धम् अस्ति कविपरत्वेनैव व्याख्यातं, यत् कारयित्र्याः एव प्रतिभायाः कारणत्वम् अत्र निरूपितम् अस्ति। तर्हि एतत् पक्षे यां विना काव्यं न प्रसरेत्, अग्रे अस्ति प्रसृतं वा। तो प्रसृतं वा यत्र काव्यम् इत्यत्र काव्यपदेन काव्याभासः ग्रहीतुं शक्यते कि प्रतिभायाः संस्कार विशेषस्य अभावे यत् किञ्चिदपि प्रसृतं तत् उपहसनीयं भवति इति। एवं कारिकायां यः शक्तिः पदार्थः वर्तते तस्य व्याख्यानं मम्मटेन कृतम्। अत्र एवं द्विधा व्याख्यानं, केवलं
कविमाश्रित्य अपरं व्याख्यानं च कविसहृदयौ उभौ आश्रित्य। वस्तुतः उभौ आश्रित्य एव व्याख्यानं करणीयम् इति प्रतिभाति, यतो हि काव्यप्रयोजनं पूर्वम् उक्तं सहृदययोः प्रयोजनम् उक्तम्, एवं च अभिनवगुप्तेन उक्तम् अपि वर्तते, कविसहृदयाख्यं विजयते। काव्यं कविसहृदयाख्यं वर्तते, कविसहृदयैः आख्यायमानं भवति, कविना क्रियमाणं सहृदयेन च भाव्यमानं भवति। एवं भावयित्रीं प्रतिभां विना काव्यम् उपहसनीयं भवति। अग्रे वर्तते निपुणता। निपुणता अपि तदुद्भवे हेतुः। निपुणता शब्दस्य व्याख्यानं वर्तते व्युत्पत्तिः। एषा निपुणता शास्त्रकाव्याद्यवेक्षणात् भवति। यः लोकः वर्तते, यानि शास्त्राणि सन्ति, एवं यानि काव्यादीनि सन्ति, तेषां लोकशास्त्रकाव्यादीनाम् अवेक्षणात्, अध्ययनात्, परिशीलनात् निपुणता जायते, व्युत्पत्तिः जायते। अत्र निपुणतापदेन या व्युत्पत्तिः उक्ता, सापि व्युत्पत्तिः वस्तुतः संस्कारः एव वर्तते, संस्कार विशेषः एव वर्तते। यतो हि लोकादीनाम् अनुभवः यः भवति, सोऽनुभवः क्षणिकः भवति न्यायमते। अतः लोकादीनाम् अनुभवः संस्कारद्वारा एव तत्र काव्यं प्रति, प्रतिभां प्रति वा उपयुज्यते। अतः निपुणता शब्देन लोकाद्यनुभवजन्यः संस्कारविशेषः एव ग्राह्यः। लोकाद्यनुभवजन्यः संस्कारः अस्ति निपुणता। अत्र कारिकायां वर्तते लोकशास्त्रकाव्याद्यवेक्षणात्। तत्र वृत्तौ लोकशब्दस्य व्याख्यानं विहितं। लोकस्य स्थावरजंगमात्मकलोकवृत्तस्य। अनेन प्रतीयते यत् कारिकायां प्रयुक्तं यत् वर्तते लोकशब्दः, स लोकशब्दः लोकवृत्तिपरः वर्तते, लोकवृत्तपरः, लोकस्वभावपरः वर्तते। लोकशब्देन लोकस्य अत्र स्वभावः ग्राह्यः। लोकः कीदृशः भवति तर्हि स्थावरजंगमात्मकः। स्थावरः जडः, जंगमः चेतनश्च आत्मानो या आत्मा स्वरूपं यस्य तस्य स्थावरजंगमात्मकस्य लोकस्य यत् वृत्तं वर्तते स्वभावः, तस्य अवेक्षणात्। यतो हि कारिकायां द्वन्द्वसमासः वर्तते, अतः अवेक्षणात् इति प्रत्येकं योजनीयम्। लोकश्च शास्त्राणि च काव्यादीनि च इति लोकशास्त्रकाव्यादीनि, तेषाम् अवेक्षणात्। अतः अवेक्षण शब्दस्य द्वन्द्वान्ते श्रूयमाणत्वात् प्रत्येकं योगः। तर्हि लोकवृत्तस्य जड़चेतनात्मकस्य लोकस्य स्वभावस्य अवीक्षणात्
अनुभवात् तत्र निपुणता भवति इति एकं वाक्यं भवति। अत्र वृत्तशब्देन स्वभावः गृहीतः। तर्हि अत्र स्वभावः यः वर्तते सोऽत्र असाधारणत्वेन ग्राह्यः। सामान्येन अयं जडः वर्तते, अयं चेतनः वर्तते, जडत्वेन चेतनत्वेन च केवलेन गृहीतः यः वर्तते लोकस्वभावः स काव्यकरणे उपयुक्तः न भवति, न उपयुज्यते। अतः असाधारणः स्वभावः तत्र ग्राह्यः। असाधारणः स्वभावः कः भवति? तर्हि यथा तत्र जातिः वर्तते, गुणः वर्तते, क्रिया वर्तते, द्रव्यं वर्तते, कः पदार्थः, कः चेतनः पदार्थः कथं चलति, क्रियां करोति, तत्र कः गुणः भवति। एवं असाधारणधर्मत्वेन ज्ञातः यः वर्तते लोकः अर्थात लोकस्वभावः स एव काव्यकरणे उपयुज्यते। येन काकः कदाचित् न दृष्टः तर्हि स न जानाति यत् काकः कृष्णः भवति अथवा हरितवर्णः भवति, श्वेतवर्णः अपि क्वचित् भवतु नाम। अतः स यदि काव्यं करोति तर्हि काकस्य हरितवर्णत्वं वर्णयति, एतेन तत् काव्यम् उपहसनीयं जायते। अतः कस्य जडस्य पदार्थस्य कः असाधारणः स्वभावः वर्तते, तत्र का जातिः वर्तते, तत्र कः गुणः वर्तते, तत्र कीदृशं तद्द्रव्यं वर्तते इति यावत् न ज्ञायते तावत् निर्दुष्टम् उपहसनीयं किमपि काव्यम्, अनुपहसनीयं किमपि काव्यं कर्तुं न शक्यते। अतः अत्र वृत्तशब्देन असाधारणः धर्मः, पदार्थानाम् असाधारणः स्वभावः तत्र ग्राह्यः। अतएव रसप्रकरणे मम्मटेन प्रोक्तं यत् लोक एवं सहृदयः अपि यः भवति स यदि लोकस्वभावं न जानाति तर्हि सोऽपि काव्यस्य भावनां कर्तुं न शक्नोति। भावयित्री प्रतिभा तत्र न भवितुम् अर्हति। अतः कविना तु लोकवृत्तं ज्ञेयमेव, किन्तु सहृदयेनापि पदार्थानां स्वभावः यः वर्तते असाधारणः स तु ज्ञेयः एव। अन्यथा ते काव्यस्य उपहासं कुर्युः। सहृदयेनापि लोकस्वभावः ज्ञातव्यः इत्यत्र प्रमाणं मम्मटस्यैव चतुर्थोल्लासे वर्तते। अभिनवगुप्तस्य रसप्रकरणस्य निरूपणस्य प्रसंगे स्वयमेव मम्मटः प्रतिपादयति यत् रसानुभवः तैः एव कर्तुं शक्यते ये लोके कार्यकारणादिभिः प्रमदादिभिः स्थायी भावस्य अनुमाने अभ्यस्ताः भवन्ति, समर्था भवन्ति। यः पूर्वपुरुषः कश्चन प्रमदा का अस्ति, स्त्री का भवति, पुरुषः कः भवति, प्रेम्णः अनुभावः कः वर्तते, भुजाकटाक्षेपादिः
एतत् सर्वं येन न ज्ञायते तेन काव्यम् अनुभवितुं न शक्यते। तत्र काव्यभावयित्री या प्रतिभा वर्तते सा प्रतिभा न समुत्पत्तुम् अर्हति। अतएव उक्तं वर्तते लोके प्रमदादिभिः कारणादिभिः स्थाय्यनुमान मानाभ्यास पाठवतां सहृदयानामेव स्थायी यदा काव्येन व्यक्तः भवति तर्हि स अभिव्यक्तः स्थायी रसपदेन व्यपदिश्यते। एवं लोकस्वभावानुजन्यः संस्कार विशेषः सहृदये भावयित्रीं प्रतिभां जनयति। एवं च कवौ कारयित्रीं प्रतिभां जनयति। अतः उभयपरत्वेन एतत् व्याख्यानं भवति। ये तु कविपरत्वेन एव व्याख्यान्ति तेषां मति तु कवेः कृते एव अपेक्षितम् एतत् वर्तते। लोकस्वभावानुज्ञानं लोकस्वभावानुभव एवं लोकवृत्तावेक्षणात् निपुणता। पुनः अग्रे शास्त्रपदं प्रयुक्तम् अस्ति। अतः शास्त्राणि कानि कानि सन्ति इति विव्रियन्ते वृत्तौ। तशास्त्राणां छन्दो व्याकरणाभिधान कोश कला चतुर्वर्ग गजतुरग खड्गादि लक्षण ग्रंथानाम् अवेक्षणात् निपुणता एवं सर्वत्र योजनीयम्। तत्र छन्दः पिंगलादि प्रणीतं शास्त्रं वर्तते एव। यः छन्दो न जानाति स काव्यं कर्तुं नालम्। एवं छन्दो यः न जानाति स काव्यं भावयितुमपि अलं न भवति। एवं व्याकरणं वर्तते, पाणिनीयादि व्याकरणं वर्तते। न केवलं पाणिनीयमेव, पाणिनीयव्याकरणं तु अस्ति एव, किन्तु अन्यान्यपि व्याकरणानि ज्ञातव्यानि, कविनापि ज्ञातव्यानि। एवं च तत्र कविना तु ज्ञातव्यानि एव, सहृदयेनापि अवश्यं ज्ञातव्यानि। अन्यथा अन्यानि व्याकरणानि यदि न ज्ञायन्ते तर्हि कश्चन महाकवि कञ्चन शब्दं यदा प्रयुङ्क्ते तदा एतत् अशुद्धम् इति कृत्वा तस्य उपहासः तत्र विधीयते। अतः व्याकरणं वर्तते पाणिनीयादि। अभिधानं वर्तते। अभिधान शब्दस्य व्याख्यानं कृतं वर्तते लिङ्गानुशासनं। वाररुचादि कोशः वर्तते, अमरकोशादि विश्वकोशादि। केचित्तु अभिधानकोश इति समासेन व्याख्यान्ति। अभिधानानां नाम्नां यः कोशः राशि माला वर्तते अमरकोशादि इत्यपि व्याख्यानं कुर्वन्ति। किन्तु अभिधान शब्दस्य लिङ्गानुशासनपरत्वेन कोशशब्दस्य च अमरविश्वादि कोशपरत्वेन व्याख्यानम् अस्ति। एवं छन्दः, व्याकरणम्, अभिधानं, कोशः, कलाः, कलानां प्रतिपादिकानि यानि शास्त्राणि भवन्ति, कामसूत्रादीनि अन्यानि, एतेषां ज्ञानस्य अभावे काव्ये कलाशास्त्रीयतत्त्वानां सन्निवेशः
कर्तुं न शक्यते। एवं चतुर्वर्ग प्रतिपादकानि यानि शास्त्राणि सन्ति, धर्मः कः वर्तते, अर्थः कः वर्तते, मोक्षः कः भवति, कामः कीदृशः भवति। अतः एतेषां चतुर्वर्गाणां प्रतिपादिकाः ये ग्रन्थाः सन्ति। एवं गजानां प्रतिपादकाः, यत्र गजानां लक्षणानि दत्तानि भवन्ति, कीदृशः गजः स्वामिनः कृते, कीदृशः वा अश्वः स्वामिनः कृते कल्याणकारी भवेत् इति गजशास्त्राणां, तुरगशास्त्राणाम् एवं खड्गादिलक्षणग्रन्थाः ये सन्ति, खड्गादीनां यानि लक्षणानि सन्ति, तेषां प्रतिपादकानां ग्रन्थानां खड्गशब्देन अत्र सर्वाः शस्त्रविद्याः गृहीता भवन्ति। तर्हि एतेषां सर्वेषां लक्षणस्य प्रतिपादकाः ये भवन्ति ग्रन्थाः, तेषाम् अवीक्षणात् निपुणता व्युत्पत्तिः अर्थात् यः संस्कारविशेषः वर्तते, स संस्कारविशेषः प्रतिभोत्पत्तिद्वारा काव्यं प्रति तदपि कारणं भवति इति आपाततः पूर्वम् अर्थः यत्र प्रतिपादितः भवति। साहित्यस्य विद्यार्थिभिः समवलोक्यते एव यत् श्रीहर्षे महाकवौ कीदृशम् अश्वविज्ञानं वर्तते, अश्वानां कथं वर्णनं करोति। यदि अश्वशास्त्रं तेन अधीतं न भवेत् तर्हि तत्र काव्ये सन्निवेशः कथं कर्तुं शक्यते। एवं एतेषां शास्त्राणां यदि अनुभवः नास्ति तर्हि एतादृंशि काव्यानि सहृदयेन भावयितुं न शक्यन्ते। अतः कवेः सहृदयस्य च कृते अपि एतत् वर्तते आवश्यकं यत् एतेषां शास्त्राणाम् अनुसन्धानं स कुर्यात्। अतएव उक्तं वर्तते काव्यकरणं सरलं नास्ति। समेषां लोकशास्त्राणां ज्ञानं यदि भवति तदैव रामायणादि सदृशानि काव्यानि रचयितुं शक्यन्ते। अतएव उक्तं वर्तते न तत्पदं न तद्वाक्यं न सा विद्या न सा कला जायते यन्न काव्याङ्गम् अहो भारो महान् कवेः इति। एवं छन्दश्च व्याकरणं च अभिधानं च कोशश्च कला च चतुर्वर्गश्च गजश्च तुर्गश्च खड्गश्च आदिः येषां तेषां छन्दो व्याकरणाभिधान कोश कला चतुर्वर्ग गज तुरग खड्गादीनां लक्षणग्रन्थानां लक्षणस्य असाधारण धर्मस्य स्वभावस्य प्रतिपादकानां ग्रन्थानाम् अवीक्षणात् निपुणता भवति। वृत्तौ कारिकायाम् अग्रे वर्तते काव्यादि अवीक्षणात्। अत्र काव्यपदेन कानि काव्यानि ग्राह्यानि तर्हि उक्तं काव्यानां च महाकविसम्बन्धिनां। महाकविना यानि काव्यानि लिखितानि तेषां काव्यानाम् अवीक्षणात् अनुभवात् जन्यः यः संस्कारविशेषः स वर्तते
निपुणता यः कश्चन सहृदयः एकमेव काव्यं पूर्वं पठितुम् एकमेव नाटकं वा द्रष्टुं प्रवृत्तः भवति तदा स तत्काव्यं नाट्यं वा वेत्तुं न समर्थः भवति। अतएव काव्यार्थभावना परिपक्वान्तःकरणः एव सहृदयः उच्यते। काव्यार्थभावना परिपक्वान्तःकरणत्वं तत्र सहृदयत्वं भवति। तो सहृदयेनापि यद्धेतव्यानि एवं यः कविः भवितुम् अर्हति कविः बुभुषुः वर्तते तेनापि महाकवि संबंधिनां काव्यानाम् अध्ययनं कर्तव्यम्। एवं कारिकायां वर्तते काव्याद्यवेक्षणात् अत्र पदं प्रयुक्तं वर्तते। आदिग्रहणेन केषां ग्रहणं भवति तर्हि उच्यते आदिग्रहणात् इतिहासादीनाम्। आदिग्रहणात् ये इतिहासादयः ग्रन्थाः सन्ति पुनश्च अन्येपि तथाविधाः ग्रन्थाः ये सन्ति तत्कालरच्यमानाः ये ग्रन्थाः सन्ति तो आदिग्रहणात् इतिहासानां च विमर्शनात्। कारिकायाम् अवेक्षणात् इति पदं प्रयुक्तम्। अत्र अवेक्षणपदस्य वृत्तिः वर्तते विमर्शनम्। विमर्शनं नाम पुनः पुनः अनुसंधानम्। पौनःपुन्येन अनुसंधानं लोकवृत्तादीनां पुनः पुनः चिन्तनं विचारः यः भवति तेन विमर्शनात् व्युत्पत्तिः भवति। पुनः अग्रे वर्तते काव्यज्ञशिक्षयाभ्यासः इति। अभ्यासः अपि तत्र कारणं भवति। अभ्यास पदेन अपि अत्र पौनःपुन्येन यत् करणं भवति काव्यस्य लेखनं भवति काव्यस्य अथवा भावनं भवति तेन जन्यः संस्कारः एव अत्र ग्राह्यः। तर्हि काव्यज्ञ शब्देन द्वौ अर्थौ विवक्षितौ। एकः कश्चन स भवति यः काव्यं करोति स काव्यज्ञः वर्तते। तो काव्यकर्ता अपि काव्यं जानाति ज्ञानाभावे काव्यं कर्तुं न शक्यते। अतः काव्यज्ञः वर्तते काव्यकर्ता अपि। एवं काव्यं यः जानाति भावयति स सहृदयोऽपि काव्यज्ञः भवितुम् अर्हति। अर्थात् यः काव्यं विचारयितुं समर्थः वर्तते। तो काव्यज्ञ पदेन उभयं गृहीतम्। तदेव विव्रियते काव्यं कर्तुं विचारयितुं च ये जानन्ति। तो ये काव्यं कर्तुं जानन्ति एवं च काव्यं ये विचारयितुं जानन्ति तदुपदेशेन करणे योजने च पौनःपुन्येन प्रवृत्तिः। अभ्यास शब्दस्य व्याख्यानं विहितं पुनः पुनः प्रवृत्ति पौनःपुन्येन प्रवृत्तिः। तर्हि काव्यं कर्तुं ये जानन्ति एतेन प्रतिपादितं यत् कश्चन कविः भवितुम् अर्हति स कविः तस्य पुरुषस्य समीपे गच्छेत् यत् यः काव्यं करोति स्वयं कविः वर्तते। अतः काव्यकर्तुः शिक्षया
एवं यः काव्यं न करोति किंतु काव्यं विचारयति, काव्ये के दोषाः भवन्ति, कानि कानि तत्त्वानि भवन्ति, अलङ्कारशास्त्रं वेत्ति, तस्मादपि शिक्षा ग्राह्या। अतः काव्यज्ञानां काव्यकाराणाम् अथवा काव्य विचारकाणां शिक्षया अभ्यासः पौनः पुण्येन प्रवृत्तिः कार्या। सहृदयः अपि एवं कुर्यात्, कविं प्रति गच्छेत् कि काव्यं कथं क्रियते, किं भवति, एवं च काव्यविचारकं प्रति गच्छेत्। अन्यथा यदि स न जानाति, सहृदयः काव्ये पठति यत् यशः शुक्लं भवति, तर्हि यशसि शुक्लगुणाभावेन स उपहासं करिष्यति। अतः कविसम्प्रदायः कः वर्तते, कविसमयः कः वर्तते, सोऽपि तत्र ज्ञातव्यः। एवं काव्यं कर्तुं विचारयितुं च ये जानन्ति, तदुपदेशेन तेषाम् उपदेशेन करणे, काव्यस्य करणे, एवं सहृदयेन काव्यस्य योजने पौनःपुन्येन प्रवृत्तिः इति त्रयः समुदिताः ये सन्ति। इति पदेन अत्र शक्तिः, लोकशास्त्राद्य अनुभवजन्य संस्कार रूपा निपुणता एवं काव्यज्ञ शिक्षा जन्याभ्यासजन्यः दृढ़ः संस्कारश्च, एते त्रयः अत्र सम्मिलिताः एव त्रयः एते इति पदेन परामृष्टाः सन्ति। अतः इति त्रयः ये सन्ति शक्ति निपुणताभ्यासाः समुदिताः, ते हेतुः सन्ति। अत्र कारिकायां हेतुः इति एकवचनं प्रयुक्तं वर्तते। तत्र एकवचनस्य प्रयोगस्य रहस्यं वर्तते यत् फलोपधायकत्वरूपं जनकत्वरूपं हेतुत्वम् एतत् समुदाये वर्तते, न तु व्यस्ते, न केवला शक्तिः, न केवला निपुणता, न च केवलः अभ्यासः। पृथक् पृथक् सन्, व्यस्तः सन्, प्रतिभोत्पत्ति द्वारा काव्यं निर्मातुम् अलं भवति, समर्थः भवति। अतः जनकता रूपां हेतुताम् एतत् त्रितये एव, एतेषां त्रयाणां समुदाये एव वर्तते इति द्योतयितुम् अत्र हेतुः इति एकं पदम् एकवचनं प्रयुक्तम् अस्ति। अत्र हेतुः इति विशेषणवाचकं पदं वर्तते। विशेष्यवाचकं पदं भविष्यति इति त्रयः, अर्थात् शक्ति निपुणताभ्यासाः। तर्हि एवं वाक्यं भवति, शक्ति निपुणताभ्यासाः हेतुः सन्ति। शक्ति निपुणताभ्यास समुदाये हेतुत्वं फलजनकत्वम् अत्र विधीयते, विधेयं वर्तते। हेतुः अत्र विशेषणं शक्ति निपुणताभ्यासाः इति विशेष्यदलं वर्तते।
तत्र नियमः प्रायेण वर्तते विशेष्यवाचकपदात् यद् वचनं भवति तदेव वचनं विशेषणवाचकपदात् भवति सा एव विभक्तिः अपि भवति। यथा नीलः घटः, अत्र विशेषणवाचक नीलपदा पदोत्तरं सु इति एकवचनं वर्तते एवं घटपदोत्तरं सु इति एकवचनम् एव वर्तते। एवं तु न भवति नीलः घटाः अर्थात् अथवा नीलः घटौ इति न भवति। एवं विशेष्यवाचक विशेषणवाचक पदयोः समानवचनकत्वस्य नियमः वर्तते, समानम् एव वचनं तत्र भवेत्। किन्तु अत्र परिष्कारः कृतः वर्तते यत् यदि विशेष्यवाचकपदात् या विभक्ति प्रयुज्यते तस्याः विभक्तेः अर्थभूता तात्पर्यभूता वा या संख्या वर्तते सा एव संख्या यदि विशेषणवाचक पदोत्तर विभक्त्या विवक्षिता भवति तदैव विशेष्य विशेषणवाचकयोः पदयोः समानवचनकत्वं भवति, एकमेव वचनं तत्र प्रयुज्यते। किन्तु यत्र विशेष्यवाचक पदात् प्रयुज्यमानया विभक्त्या अन्या संख्या विवक्षिता भवति, विशेषणवाचक पदात् विभक्त्या विशेषणवाचक पदोत्तर विभक्त्या अन्या च संख्या विवक्षिता भवति, तर्हि तत्र समान वचनकत्वं नास्ति इति नियमः अस्ति। अतएव वेदाः प्रमाणम्। अत्र वेदाः इति विशेष्यवाचक वेद इति विशेष्यवाचक पदोत्तर विभक्ति वर्तते, जस विभक्ति, तेन तत्र वेदेषु बहुत्व संख्या विवक्षिता वर्तते। किन्तु प्रमाणम् इत्यत्र एकत्व संख्या प्रमाण इति पदोत्तर प्रमाण इति शब्दोत्तर विभक्ति या वर्तते सुविभक्ति तया तु एकत्व संख्या विवक्षिता अस्ति। तस्मात् कारणात् तत्र यथा समानवचनकत्वं न भवति एवं जात्याकृति व्यक्तयः पदार्थः इत्यत्रापि यथा विशेष्य विशेषणवाचक पदयोः समानवचनकत्वं न भवति तथैव अत्रापि ज्ञेयम्। यतो हि विशेष्यवाचक पदं यत् वर्तते समुदिताः त्रयः शक्तिव्युत्पत्त्यभ्यासाः इति पदं वर्तते। शक्तिव्युत्पत्त्यभ्यास इति शब्दोत्तरा या वर्तते विभक्ति जस विभक्ति केन तत्र बहुत्व संख्या विवक्षिता, किन्तु हेतुत्वं हेतुपदोत्तरा या वर्तते विभक्ति सुविभक्ति तया तो एकत्व संख्या विवक्षिता अस्ति, अतः एकवचनत्वं दत्तम्। अनेन सूचितं यत् शक्त्यादीनां समुदाये एव जनकता अस्ति, प्रतिभायाः तद्वारा काव्यस्य च जनकता तत्रैव भवति। एतेषां शक्त्यादीनां पदार्थानां प्रतिपोत्पत्तिद्वारा काव्यं प्रति कारणत्वं यत् वर्तते तत् कारणत्वं दण्डचक्रादि न्यायेन वर्तते। यथा घटं प्रति दण्डादीनां दण्डमृत्तिका चीवरादीनां समुदायः एव यथा तत्र कारणं भवति। एवं समुदाये जनकता रूपां कारणतां द्योतयितुम् अत्र हेतुः इति एकवचनं दत्तं। तदेव उच्यते इति त्रयः समुदिताः काव्यस्य उद्भवे निर्माणे समुल्लासे च हेतुः न तु व्यस्ताः। व्यस्ताः एते हेतवः न भवन्ति। तदुद्भवे
कारिकायां तत्पदम् अस्ति, तत्पदेन काव्यं गृह्यते, तो काव्यस्य इति व्याख्यातम्। कारिकायाम् उद्भव शब्दः वर्तते, तत्र उद्भव शब्दस्य व्याख्यानं कृतं वर्तते निर्माणे समुल्लासे च। अत्र अत्र अन्ये व्याख्यान्ति यत् उद्भव शब्दस्य निर्माणरूपः अर्थः कविपक्षम् आश्रित्य कृतः कि एते त्रयः समुदिताः एव काव्यस्य निर्माणे हेतु भवन्ति इति। समुल्लासे च इति सहृदयम् आश्रित्य व्याख्यानं कृतं वर्तते यत् समुल्लासे अर्थात सहृदये काव्यस्य यः समुल्लासः भवति, प्रसारः भवति, सहृदयान्तःकरणे काव्यस्य यः प्रवेशः भवति, तत्र समुल्लासे एते समुदिताः एव त्रयः हेतु भवन्ति। एतेषाम् एकस्यापि अभावे सहृदयेऽपि कारयित्र्याः प्रतिभायाः भावयित्र्याः प्रतिभायाः उत्पत्तिः न संभवति, अतः काव्यस्य समुल्लासः तत्र न भवति इति उभयपरत्वेन यत् व्याख्यानं कृतं वर्तते तत्र अस्ति। तो हेतुः सन्ति एते न हेतवः, किन्तु व्यवहारे उच्यते यत् शक्तिः अपि हेतुः, निपुणता अपि हेतुः, अभ्यासः अपि हेतुः। तर्हि हेतुपदस्य प्रत्येकं यः व्यवहारः वर्तते तत्र हेतुपदेन स्वरूपयोग्यता तत्र द्योत्यते। यत् एते व्यस्ताः ये सन्ति, ते व्यस्ताः यदि स्वरूपयोग्यता आश्रियते तर्हि एते व्यस्ताः हेतवः सन्ति, हेतुः न सन्ति। व्यस्ताः एते ये सन्ति तेषु यदि स्वरूपयोग्यता विवक्षिता वर्तते तर्हि एवं वक्तुं शक्यते यत् व्यस्ताः एते हेतवः सन्ति न तु हेतुः। एवं स्वरूपयोग्यताम् आश्रित्य बहुवचनस्य व्यवहारः भवति। यथा घटनिर्माणे दण्डादिषु स्वरूपयोग्यता भवति, यथा घटं प्रति दण्डोऽपि कारणम् उच्यते, मृत्तिकापि कारणम् उच्यते, हेतुः उच्यते। तत्र हेतुपदेन तत्र तेषु स्वरूपयोग्यत्वं बोध्यते इति। अत्र तु मम्मटेन एक वचनं प्रयुज्य एतेषां त्रयाणां हेतुत्वम् अर्थात जनकत्वं प्रतिपादितम्। सहकारी विरहः यदा भवति तदा तत्र तेषु स्वरूपयोग्यता वर्तते। इत्थं काव्यप्रकाशे काव्यकारणं यत् प्रतिपादितम्, अत्र तु बहूनि व्याख्यानानि सन्ति, किन्तु एकमेव व्याख्यानम् आश्रित्य प्राधान्येन मया अत्र प्रतिपादितं यत् एते शक्त्यादयः शक्तिनिपुणताभ्यासाः संस्कारविशेषाः सन्ति। एते यदा सम्मिलिताः भवन्ति तदा अन्तःकरणे नवनवविषयाकारः परिणामः जायते। एवं नवनवविषयाकारपरिणामविशिष्टा या प्रज्ञा भवति सा प्रज्ञा एव प्रतिभा भवति। इत्थं समस्तानां शक्त्यादीनां प्रतिभोत्पत्तिद्वारा काव्यं प्रति कारणत्वं मम्मटेन प्रतिपादितम्। एतत् संस्कार विशेषत्रय विशिष्टम् एव अन्तःकरणं तत्र नवनवाकारं धारयति। एवं प्रतिभोत्पत्ति द्वारा काव्यस्य कारणत्वं प्रतिपादितम् इति एकः पक्षः यत्र अस्ति, किन्तु प्रायेण सर्वे टीकाकाराः कविपक्षमेव समाश्रित्य व्याख्यातवन्तः।